ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अयं मुहूर्तः सुमुहूर्तोऽस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव येषामिन्दीवरस्यामो हृदयस्थो जनार्दन। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्नराजो गणाधिप धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजानन वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वज। अष्टावष्टौ च नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशनिर्गमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरैरपि सर्वविघ्नच्छिदे तस्मै गणाधिपतये नमः।